नमः सर्वेभ्यः सुस्सायं च। अद्य सर्वदर्शने शून्यवादः इति विषयं पठामः। शून्यवादः बौद्धदर्शने माध्यमिकानां विभागस्य वादः वर्तते। तर्हि आदौ बौद्धदर्शनं किम् इति पठनीयमस्ति। बौद्धाः चतुर्विधाः सन्ति। वैभाषिकाः, सौत्रान्तिकाः, योगाचाराः, माध्यमिकाः चेति। तत्र वैभाषिकाः हीनयाने अन्तर्भवति, सौत्रान्तिकाः, योगाचाराः, माध्यमिकाः च महायाने अन्तर्भवति। वैभाषिकेषु प्रमुखः वर्तते वसुबन्धुः। सौत्रान्तिकाः सन्ति कुमारलातः, श्रीलातः, धर्मत्रातः, बुद्धदेवः च। योगाचाराः सन्ति मैत्रेयनाथः, असङ्गः, स्थिरमतिः, दिङ्नागः, धर्मकीर्तिः, धर्मपालः च। माध्यमिकाः सन्ति नागार्जुनः, आर्यदेवः, शान्तरक्षितः च। वैभाषिकाः बाह्यार्थप्रत्यक्षवादिनः सन्ति। सौत्रान्तिकाः बाह्यार्थ अनुमेयवादिनः सन्ति। योगाचाराः विज्ञानवादिनः सन्ति। माध्यमिकाः शून्यवादिनः सन्ति। किं नाम बाह्यार्थप्रत्यक्षवादः? बाह्यार्थं प्रत्यक्षरूपेण सत्यं, संसारः निर्वाणः च सत्यं। बाह्यार्थ अनुमेयवादः अस्ति बाह्यार्थम् अनुमेयरूपेण सत्यं, संसारः सत्यं, निर्वाणः असत्यं। विज्ञानवादः अस्ति चित्तमेव बाह्यपदार्थत्वेन वर्तते, संसारः असत्यं, निर्वाणः सत्यं। शून्यवादः वर्तते केवलं शून्यमेव सत्यसत्ताकम्, संसारः निर्वाणः च असत्यम् इति। तत्र वैभाषिकानां ग्रन्थाः वर्तन्ते। अभिधर्मज्ञानप्रस्थानशास्त्रम्, अस्य कर्ता कात्यायनीपुत्रः वर्तते। अभिधर्मकोशः नाम ग्रन्थः वसुबन्धुः लिखितवान्। समयप्रदीपिका नाम ग्रन्थः अपि वैभाषिकानाम् एव वर्तते। सौत्रान्तिकानां ग्रन्थाः सन्ति सूत्रपिटकं, कल्पनामण्डितकम्, अस्य कर्ता वर्तते कुमारलातः, कल्पनामण्डितकम्। श्रीलातस्य ग्रन्थः वर्तते विभाषाशास्त्रम्। पुनः धर्मत्रातः, बुद्धदेवः सर्वे लिखितवन्तः। योगाचाराणां ग्रन्थाः सन्ति मध्यान्तविभागः, अभिसमयालङ्कारः, सूत्रालङ्कारः, महायानोत्तरतन्त्रः, धर्मधर्मताविभागः। धर्मधर्मताविभागस्य कर्ता वर्तते मैत्रेयनाथः। पुनः प्रमाणवार्तिकं, न्यायबिन्दुः, हेतुबिन्दुः, प्रमाणनिश्चयः, वादन्यायः, सम्बन्धपरीक्षा, एते सर्वे विज्ञानवादस्य ग्रन्थाः सन्ति। योगाचाराणां ग्रन्थाः सन्ति। तत्र न्यायबिन्दुः इति नाम श्रुत्वा नैयायिकानां ग्रन्थः इति मिथ्याधारणा जायते, किन्तु ग्रन्थोऽयं योगाचाराणां वर्तते, बौद्धानां वर्तते। पुनः माध्यमिकानां ग्रन्थाः सन्ति
साहस्रिका प्रज्ञापारमिता उपायकौशल्यं विग्रहव्यावर्तिनी माध्यमिकशास्त्रं चेति। पुनः अभिधर्मज्ञानप्रस्थानशास्त्रम् इति कात्यायनीपुत्रस्य ग्रन्थः वर्तते खलु। अस्य भाष्यं वर्तते अभिधर्मविभाषाशास्त्रम्। वसुबन्धोः अभिधर्मकोशस्य भाष्यग्रन्थाः सन्ति। स्थिरमतेः तत्त्वार्थः, दिङ्नागस्य मर्मप्रदीपः, यशोमित्रस्य स्फुटार्था च। समयप्रदीपिका नाम ग्रन्थस्य व्याख्याग्रन्थः वर्तते सङ्घमित्रस्य कोशकरकः। माध्यमिकशास्त्रं नाम ग्रन्थस्य माध्यमिकानां ग्रन्थः वर्तते। अस्य भाष्यग्रन्थाः सन्ति। ग्रन्थौ स्तः श्रीभव्यस्य प्रज्ञाप्रदीपा, चन्द्रकीर्तेः प्रसन्नपदा च। इदानीं शून्यवादतत्त्वं नो चेत् शून्यवादतत्त्वानि कानि इति पश्यामः। तत्र भावनाचतुष्टयं वर्तते। सर्वं क्षणिकं, सर्वं दुःखं, सर्वं स्वलक्षणं, सर्वं शून्यम्। नेदं रजतम् इत्यत्र दर्शनक्रिया, तत्कर्ता तत्कर्मादिकं च निषिद्धं भवति। शुक्तिका इदन्ता रजतत्वं च अत्र निषिध्यन्त इत्यतः सर्वेषाम् असत्यत्वम्। सर्वसत्यत्वभ्रमव्यावर्तनेन सर्वशून्यतायामेव पर्यवसानम्। एतदेव भिक्षुपादप्रसारणन्यायेन क्षणभङ्गाद्यभिधानम्। भावनाचतुष्टयवशात् निखिलवासनानिवृत्तौ परनिर्वाणं शून्यरूपं सेत्स्यति। गुरूक्तस्य अङ्गीकरणात् उत्तमाः, पर्यनुयोगस्य अकरणात् अधमाः चेत्यतः मध्यमाः। गुरूक्तस्य अङ्गीकरणात् उत्तमाः, पर्यनुयोगस्य अकरणात् अधमाः चेत्यतः मध्यमाः। यद्यपि शून्यशब्दः स्वसत्ता असद्भावबोधकः, तथापि माध्यमिकनये अनिर्वचनीयतावचनः शून्यशब्दः। पदार्थस्वरूपनिर्णये चतस्रः वृत्तयः भवन्ति। अस्ति, नास्ति, तदुभयं, तन्न उभयं चेति। परमतत्त्वं तु तदितरमेव। तत्तु न सत्, न असत्, न सदसत्, न च अनुभयात्मकम्। वस्तु नैकान्तिकं सत्, नैकान्तिकम् असत्, किन्तु तयोः मध्यबिन्दौ एव तन्निर्णयः। तथा हि शून्यम् अस्तेः नास्तेः च मध्यबिन्दुः। अर्थात् एकं मापिकां स्वीकुर्मः। तत्र 0तः 10 पर्यन्तं। तत्र मध्यबिन्दु कुत्र वर्तते? 5 इत्यत्र वर्तते खलु। तर्हि एकत्र सत् अस्ति, एकत्र असत् अस्ति। शून्यं नाम किं? तस्य मध्यबिन्दु एव भवति इति शून्यवादः। शून्यं न अभावः, अभावस्य भावसापेक्षत्वात्। किमपि अभावः, घटाभावः वर्तते इति चेत् तत्र कुत्रापि घटः अस्ति इति अर्थः। शून्यम् अभावः अस्ति इति वक्तुं न शक्यते, यतोहि शून्यं कुत्रापि अस्ति इति वक्तुं न शक्यते। सत्यं द्विविधं भवति, पारमार्थिकं सांवर्तिकं च।
पारमार्थिकं पुनः द्विविधं भवति वास्तविकम् अर्थात् शून्यम् अवास्तविकम् अर्थात् अविद्या अतो भावाभावान्तद्वयरहितत्वात् तत्स्वभाव अनुत्पत्तिलक्षणा शून्यता मध्यमा प्रतिपत् मध्यमो मार्ग इत्युच्यते नानारूपं जगत् शून्यस्यैव विवर्तात्मकं तच्च अनिर्वचनीयम् इदमित्थन्ततया वक्तुम् अशक्यत्वात् शून्यता एव सत्यं वास्तविकच्च शून्यता नाम प्रतीत्यसमुत्पादः नागार्जुनेन शून्यतायाः कल्पितः अर्थः एवमुक्तं प्रतीति असमुत्पादः इति प्रतीत्य तत्समुत्पन्नं नोत्पन्नं तत्स्वभावतः इत्यर्थः कस्यचन नाशात् परम् अन्यस्य सृष्टिः प्रतीतेः उत्पत्तिः भवति प्रतीतिविषयत्वेन वस्तुत्पत्तिः न स्वभावतः इत्यर्थः उत्पत्तेः पूर्वक्षणपर्यन्तं यत् शून्यं वर्तते तदेव प्रत्ययः यथा बीजोपमर्देन अङ्कुरः अङ्कुरोपमर्देन काण्डः काण्डोपमर्देन नाकः नालः नालोपमर्देन शुकः शुकोपमर्देन पुष्पं पुष्पोपमर्देन फलम् इति नानुपमृद्य प्रादुर्भावात् इति न्यायः तथैव आहुः असदेव इदमग्र आसीत् एकमेव अद्वितीयं तस्मात् असतः सज्जायत न स्वतो नापि परतो न द्वाभ्यां नाप्यहेतुतः उत्पन्ना जातु विद्यन्ते भावाः क्वचन केचन कस्मिंश्चित् दैशिके कालिके वा आधारे कश्चिदपि आधेयपदार्थः केनापि सम्बन्धेन न स्वतः उत्पद्यते न परतः न वा उभयतः उत्पद्यते अनिरोधमनुत्पादम् अनुच्छेदमशाश्वतम् अनेकार्थम् अनानार्थम् अनागममनिर्गमम् यः प्रतीत्यसमुत्पादम् प्रपञ्चोपशमं शिवं देशयामास सम्बुद्धस्तं वन्दे वदतां वरम् अत्रैव नागार्जुनः शून्यता इत्यस्य स्थाने प्रतीत्यसमुत्पादः अत्र श्लोके अस्ति खलु यः प्रतीत्यसमुत्पादं प्रपञ्चोपशमं शिवम् इति उक्तवान् कः उक्तवान् नागार्जुनः उक्तवान् एतदेव बौद्धानां विशेषतः माध्यमिकानां शून्यवादः वर्तते विज्ञानवादयोरन्तर्भावः महायानसम्प्रदाये किञ्च बाह्यप्रत्यक्षवाद बाह्य अनुमेयवादयोः समावेशः हीनयानसम्प्रदाये वर्तते शून्यवादस्य अर्थात् माध्यमिकवादस्य प्रवर्तकः आसीत् नागार्जुनः माध्यमिककारिकाभिधे स्वकीये ग्रन्थे प्रसिद्धं शून्यवादं विदधान तत्र सः पाण्डित्यपूर्णं विवेचनं वादस्य अस्य कुर्वाणः प्राप्यते शून्यवादे संस्कृतभाषायां बहवः ग्रन्थाः लिखिताः अभूवन् परं दुःखमिदं न ते प्राप्यन्ते शून्यवादिनः मन्यन्ते यन्न मानसिकस्य न च बाह्यस्य वस्तुनः
अस्तित्वमस्ति। सर्वमपि शून्यम्। इदं शून्यम् अनिर्वचनीयम्। एतत् सदसद्भ्यां विलक्षणं। सच्च असच्च उभयमपि शून्यस्य गर्भे प्राप्तनिर्वाणं सदवतिष्ठते। नेदम् अभावात्मकं परमलक्षणमस्ति। अविद्यया अस्मादेव शून्यात् समस्तमपि जगत् अभिव्यक्तं भवति। वज्रयानस्य दार्शनिकदृष्टिः शून्यवादस्य वर्तते। माध्यमिकस्य विशेषता संसारः असत्यः, निर्वाणः असत्यः इति वर्तते। बौद्धदर्शनं वस्तुतः निस्वभावमनिर्वचनीयलक्षणमिदं शून्यमेव परमतत्त्वं मन्यते। इदमेव महानिर्वाणपदमस्ति। इदमेव पदमासाद्य साधकः प्राप्तपरमपदः भवति। नातः परं किमपि गन्तव्यं। यथा उच्यते, मुख्यो माध्यमिको विवर्तमखिलं शून्यस्य मेने जगत्। योगाचारमते तु सन्धिमतयस्तासां विवर्तोऽखिलः। अर्थोऽस्ति क्षणिकस्त्वसावनुमितो बुद्धेति सौत्रान्तिकः। प्रत्यक्षं क्षणभङ्गुरं च सकलं वैभाषिको भाषते। भगवान् बुद्धः आत्मानं किञ्च जगत् अधिकृत्यापि उपदेशं कुर्वाणो दृश्यते। अत्र ते दार्शनिकाः विचाराः समुपस्थाप्यन्ते, यां तदीया धर्मोपदेशा अवलम्बन्ते। एवंविधा विचाराः सन्ति चत्वारः: प्रतीत्यसमुत्पादः, कर्म, क्षणिकवादः, आत्मनो अनस्तित्वम्। अत्र तृतीयविचारः वर्तते क्षणिकवादः। क्षणिकवादः अस्ति सर्वाण्यपि वस्तूनि सन्ति अनित्यानि इति। यदपि नित्यं स्थास्नु च प्रतिभासते तदपि नश्वरमस्ति इति क्षणिकवादः। एवं शून्यवादः, क्षणिकवादः च समाप्तः। धन्यवादः।